इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः निक्षितः शास्त्री। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य सायं चतुर्वादने पञ्चमं वीवा टेक इति आयोजनं सम्बोधयिष्यति। विश्वदात्री सूचकांकानुसारं भारतदेशः विश्वस्य चतुर्दशतमः सर्वाधिकः परोपकारी देशः। केन्द्रप्रशासनेन अधुना पर्यन्तं राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च 69,26,000,000,000 कोरोना प्रतिरोधि सूच्यौषधानि प्रदत्तानि। निखिलेपि देशे साम्प्रतं यावत् 87,25,000,000,000 कोरोना प्रतिरोधि सूच्यौषधानि जनेभ्यः वितरितानि। अपि च अन्ताराष्ट्रिय क्रिकेट परिषदा विश्व टेस्ट चैम्पियनशिप प्रतियोगितायाः विजेतृदलस्य उपविजेतृदलस्य च कृते पुरस्कार राशेः घोषणा कृता। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तः भवत्यश्चापि यथा योग्यं सूच्यौषधं स्वीकृत्य अस्माभि सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधम् अपि समवधानता अपि। प्रधानमन्त्री नरेन्द्र मोदी अद्य सायं चतुर्वादने पञ्चमं वीवा टेक इति आयोजनं सम्बोधयिष्यति। प्रधानमन्त्री वीवा टेक इत्यस्मिन् आयोजने मुख्यं भाषणं दातुं सम्मानित अतिथिरूपेण समाहूतः अस्ति। अस्मिन् आयोजने फ्रांसस्य राष्ट्रपतिः इमैनुअल मैक्रों, स्पेनस्य प्रधानमन्त्री पेड्रो सांचेज, विभिन्न यूरोपीय देशानां मन्त्रिणः सांसदाश्च सम्मिलिताः भविष्यन्ति। अस्मिन् कार्यक्रमे एप्पलस्य सीईओ प्रमुखः टिम कुक, फेसबुकस्य अध्यक्षः मुख्याधिकारी मार्क जकरबर्ग तथा च माइक्रोसॉफ्टस्य अध्यक्षः ब्रेड स्मिथ इति प्रभृतयः प्रमुखाः व्यवसायिनश्च सहभागितां करिष्यन्ति। विश्वदात्री सूचकांकस्य 21,000,000,000 संग्रहण प्रपत्रस्य अनुसारं भारतदेशः विश्वस्य 14वां सर्वाधिकः परोपकारी देशः विद्यते। भारतदेशः अधुना विश्वस्य शीर्षविंशति उदारदेशेषु सम्मिलितः अस्ति। शीर्षस्थ दशस्थानेषु ऑस्ट्रेलिया न्यूजीलैंड देशौ सम्मिलितौ स्तः। केन्द्रप्रशासनेन अधुना पर्यन्तं राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च 69,26,000,000,000 कोरोना प्रतिरोधि सूच्यौषधानि प्रदत्तानि सन्ति। स्वास्थ्य परिवार कल्याण मन्त्रालयेन कथितं यत् इदानीम् अपि राज्येषु केन्द्रशासित प्रदेशेषु च 5,00,000,000+ कोरोना प्रतिरोधि सूच्यौषधानि उपलब्धानि सन्ति। देशे साम्प्रतं यावत् 87,00,25,000,000,000 कोरोना प्रतिरोधि सूच्यौषधानि जनेभ्यः वितरितानि सन्ति। अवधेयास्पदं यत् देशे विश्वस्य बृहत्तमं सूच्यौषधाभियानं अस्य वर्षस्य जनवरी मासे 16 दिनांके समारब्धमासीत्। देशे सूच्यौषधाभियानस्य तृतीये चरणे साम्प्रतं यावत् 28 राज्येषु 9 केन्द्रशासित प्रदेशेषु च 18 वयोवर्गात् 44 वयोवर्गीये 35,000,434,00,000 जनाः कोरोना सूच्यौषधस्य प्रथमयात्रा, सममेव 33,000+8,00,000 जनाः सूच्यौषधस्य द्वितीय यात्रां समधिगतवन्तः। अन्ताराष्ट्रिय क्रिकेट परिषदा आईसीसी इत्यनेन विश्व टेस्ट चैम्पियनशिप प्रतियोगितायाः विजेतृदलस्य उपविजेतृदलस्य च कृते पुरस्कार राशेः घोषणा कृता। भारत न्यूजीलैण्डयोः मध्ये भावि निर्णायक स्पर्धायाः विजेतृदलाय 12,00,000,000 अपि च उपविजेतृदलाय 6,00,000,000 प्रदास्यन्ते। एषा निर्णायक स्पर्धा उभयोः देशयोः मध्ये अस्य मासस्य 18 साउथैम्प्टन क्रीडांगणे भविष्यति। इति वार्ताः।